यमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः श्यामः वर्णस्वरः मात्राबलं सामसन्तानः इत्युक्तस्वीक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवत्ससम् अदानस्सहंहिताय उपनिषदं व्याख्यास्यामः पञ्चस्वतीकरणेषु पूर्वरूपम् आदित्य उत्तररूपम् आपसन्धिः वैद्युतः सन्तानम् इत्यभिज्योतिषम् तथादिविद्यम् आचार्य पूर्वरूपम् अन्ते वायुत्तररूपम् विद्यासन्धिः प्रवचनगुं सन्तानम् इत्यदिविद्यम् अथादिप्रजन् मातापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्तानम् इत्यदिप्रजन् अथाध्यात्मम् अपराहणम् पूर्वरूपम् उत्तराहणोत्तररूपम् वाक्सन्धिः जिह्वा सम्प्राणम् इत्यध्यात्मम् इति वामहासहुंहिताः एवमेकामहासहुंहिता व्याख्यातादेव सन्धीयते प्रगया वधुभिः ब्रह्मवत्सेन अन्नाद्येन सुवर्गेण लोकेन यस्सन्दधां ऋषभो विश्वरूपः सन्दोग्योऽमृता सम्बभूव तमेन्द्रो मेधया शृणोतु नमुदस्य देवदारुणो भूयासं शरीरं मे विदर्शनं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवं ब्रह्मणोऽसोऽसि मेधया आवतन्ति विकन्वानां कुर्वाणासीरमात्मनः वासागुंसिमभगावस्य अन्नपाने च सर्वदा ततो मे शिरनामः योमसां वसुभिः सह स्वाहा आवायन्तु ब्रह्मचारिणः स्वाहा यतो गणेशानि स्वाहा वेदान्तस्य शोभानि स्वाहा तन्वामघप्रविशानि स्वाहा समामघप्रविश स्वाहा तस्मिन्
स्वाहा प्रतिवेशोषि प्रमापद्यस्व भूर्भुवस्सु परिजिमायेता तिस्रो हृदयः तासामुखमैतान् चतुर्थे माहासमस्य प्रवेदयते महैः तद्ब्रह्म सात्मा अन्नान्यज्ञदेवताः भूरिव अयं लोकः भुवरित्यन्तरिक्षं सुवरित्यौ लोकः महरित्यादित्यः आदित्येन वाव सर्वे महीयन्ते भूरिव अग्निः भुवरिति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि महीयन्ते भूरिव भुव इति सामानि सुवरिति अजो पुंसि मह इति ब्रह्म ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति ज्ञानः मह इत्यन्नः अन्नेन वाव सर्वे प्राणा महीयन्ते तदस्रो व्याहृदयः कायो वेद स वेद ब्रह्म सर्वेऽस्मै देवा भविमागन्ते स एषो न हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण दालुके येन स्तन इवावलम्बते सेन्द्रयोनिः यत्र सुखे शान्तो विवर्तते यमोह्य शीर्षकभाले भूरियज्ञौ प्रतिष्ठति भुव इति वायो सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिः वाक्पतिः शस्यस्पतिः श्रोत्रपतिः विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मप्राणायामं मन आनन्दं शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्व प्रत्यन्तरिक्षं द्यौ दिशो वान्तरदिशाः अग्ने वायुरादित्यः चन्द्रमा नक्षत्राणि आवोषधयो वनस्पतयः आकाश आत्मा नित्यविभूतम् अनाद्यात्मं प्राणो प्राणो उदानः समानः चक्षुश्रोत्रं मनोमानः तत्सर्वमाहुं सद्गुणामास्ति मध्या एकदधिकाय ऋषिरगोचते पान्तं वा इदं सर्वं पान्तेनैव पान्तर्गुस्पृणोतीति ओमिति ब्रह्म ओमिति सर्वम् ओमित्येकदनुकृतिः अनुवाप्योत्सावयेत्यासावयन्ते ओमिति सामानि गायन्ते ओं सोमिति सहस्राणि सपुंसन्ति ओमित्यर्जुर्प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमसुराणाति ओमिति ब्राह्मणः प्रवचन्नाः ब्रह्मोपाप्नमानीते ब्रह्मैवोपाप्नोति स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपस्य स्वाध्याय प्रवचने च तमस्य स्वाध्याय प्रवचने च समस्य स्वाध्याय प्रवचने च अग्न्यस्य स्वाध्याय प्रवचने च
अग्निहोत्रं च स्वाध्याय प्रवचने च आदिकयस्य स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजास्य स्वाध्याय प्रवचने च प्रजनस्य स्वाध्याय प्रवचने च प्रजातिस्य स्वाध्याय प्रवचने च सत्यमिति सत्यवसारादीधरः तपैति तपोरित्यपौरुषेभिः स्वाध्याय प्रवचने ये वेति नामो मौद्गल्यः तद्धितमः अहं वृक्षस्य वेदिव कीर्तिर्जन्यदेव ऊर्ध्वभवित्रो वादिनीव समृतमस्ति द्रविणपुंसवस्य सुमेधा अमृतोषितः आचार्याय प्रियन्दनमादत्य प्रजातन्त्रम् आव्यवसेत्सेहि सत्यान्नप्रमदितव्यम् धर्मान्नप्रमदितव्यम् कुशलान्नप्रमदितव्यम् बुद्धैर्नप्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्नप्रमदितव्यम् देवविदुरार्याभ्यान्नप्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनमन्यानि तन्माणि तानि सेवितव्यानि मोहितकानि यान्यस्माकं सुचरित्राणि तानि मयोपास्यानि मोहितकानि एके शास्त्रयासो ब्राह्मणाः येषां प्रयासनेन प्रस्वपितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् प्रिया देयम् प्रिया देयम् संविता देयम् अतयति ते कर्म विचिकित्सा वा विद्यविचिकित्सा वा स्यात् एकत्र ब्राह्मणाः सम्बन्धिनः युक्ता आयुक्ताः अनुक्षा धर्मनामास्युः यदा ते तत्रवर्तेरन् तदा तत्रवर्तेताः अदाद्याः वर्तेरन् तदा तेषु वर्तेताः एष आदेशः एष उपदेशः एषा वेदो वनिषते एतदनुशासनम् एवमुपासितव्यम् एवमुपैतदुपास्यम् तन्नो मित्रः संवर्णः तन्नो भवत्वर्जमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावीत् तद्भक्तारमावीत् आवीर्नाम् आवीत् भक्तारम् ॐ संयक्रियादिशो न्यूनं सम्पूर्णतां यातु सत्यो वन्दे नमस्कृतम् इति विद्यालपो योनिवयो निर्वैतुरीटिनः वाक्यन्येनार्चितो देवभ्यतां मे जनार्दनः श्रीजनार्दनप्रियताम् वेदाक्षराणि यावन्ति पठितानि त्रयान्तिभिः तावन्ति हरिनामानि कीर्तितानि न स्मरणयः वेदमेवजयवेदमितदाकालमलङ्कृतः मज्जयागुपरं धर्म उदभोम्य उच्यते अक्षरविवर्जितं न्यूनातिरिक्तं यद्येत् आवेद्येत् ततो न ऊर्ध्वभागाय हरिवो वर्तमानः यदात्रो द्रव्यो मणिभोद्रां राशि भूयिष्ठवादो पनते स्याम ब्रह्म